दशकम् 66 गोपीजन आह्लादम् उपयातानां सुदृशां कुसुमायुध बाणपातविवशानाम् अभिवाञ्छितं विधातुं कृतमतिरपि ताजगाधवाममिव गगनगतं मुनिनिवहं श्रावयितुं जगिध कुलवधूधर्मं धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम् आकर्ण्यते प्रदीपं वाणीम् एणीदृश परं दीनाः मामा करुणा सिन्धो परित्यजेदि अधिचिरं विलेपुस्ताः तासां रुदितैर्लपितैः करुणाकुल मानसो मुरारे त्वं ताभिः समं प्रवृत्तो यमुनापुलिनेषु काममभिरन्तुं चन्द्रकरस्यन्दलसत् सुन्दरयमुना तडान्तवीथीषु गोपीजनोत्तरीयैः आपादित संस्तरोऽन्यषीदस्त्वं सुमधुरनर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैः त्वं मङ्गनालोकमाकुली च कृशे वासोहरणदिने यद्वासोहरणं प्रतिश्रुतं तासां तदपि विभोरसविवश स्वान्तानां कान्द सुब्रुवाम् अदधाः कन्दलितघर्मलेशं कुन्द मृदुस्मेरवक्त्र पादोजं नन्दसुत त्वां त्रिजगत्सुन्दरम् उपगूह्य नन्दिता बालाः विरहेष्वङ्गारमयः शृङ्गारमयश्च सङ्गमे हि त्वं नितराम् अङ्गारमयः तत्र पुनः सङ्गमेऽपि चित्रमिदम् राधातुङ्गपयोधर साधूपरीरम्भ लोलुपात्मानम् आराधये भवन्तं पवनपुराधीश शमय सकलगदान्।